अस्य श्रीधर्मराजमन्त्रस्य ॐ अस्य श्रीधर्मराजमन्त्रस्य वामदेव ऋषिः वामदेव ऋषिः गायत्री छन्दः गायत्री छन्दः शमनदेवता शमनः देवता अस्माकं सद्गुरुदेवस्य अस्माकं सद्गुरुदेवस्य संत श्री आशारामजी महाराजस्य संत श्री आशारामजी महाराजस्य उत्तम स्वास्थ्यर्थे उत्तम स्वास्थ्यर्थे सकलापद विनाशनार्थे च सकल आपद विनाशनार्थे शनार्थे च जपे विनियोगः जपे विनियोगः। ॐ क्रौं ह्रीं मां वैवस्वताय धर्मराजाय भक्तानुग्रहकृते नमः। वैवस्वताय धर्मराजाय भक्तानुग्रहकृते नमः। ॐ क्रौं ह्रीं मां वैवस्वताय धर्मराजाय भक्तानुग्रहकृते नमः। ॐ क्रौं ह्रीं मां वैवस्वताय धर्मराजाय